हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम् अश्वपूर्वामृतपत्यां हस्तिनाथप्रबोधिनी श्रियं देवीमुपद्वये श्रीमादेवी कृष्णां कांसोऽस्मिनां हिरण्यप्राकारां मातां ज्वलन्तीं तृप्तां कल्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपद्वये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीं नश्यतां त्वां गृहे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तदमिषोदबिल्वः तस्य फलानि तपसानुदन्तु मायाश्च बाह्या अलक्ष्मीः उभयतुमां देव सह कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिवृद्धिर्ददातु मे क्षुत्पिपासामलां ज्येष्ठामलक्ष्मीं नाशयाम्यहम् अहोहिमसमृद्धिं च सर्वादहिर्मुदमे गृहात् गन्धद्वारां दुरादर्शां नित्यपुष्टां च लेशिनीं ईश्वरीं सर्वभूतानां तामिहोपद्वये श्रियं मनसः कामवाकूतिं वाचः सत्यवशीमहि पशूनां रूपमन्यस्य मयि श्रीश्रयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनी आपःसृजन्तु सिक्तानि चिक्लीतव मे गृहे निजदेवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं सुवर्णाख्येममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः आर्द्रां यत्करिणीं यष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योऽश्वान् विन्देयं पुरुषानहम् महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात्।